Saya memberi kacung सर्वपापमरोहि सर्वक्लेशमरोहि सर्वदुःखमरोहि चन्दनस्य महापुण्यं पवित्रं पापनाशनं आपतहरस्य रक्षन्ति सर्वदा बन्धद्वारं आरक्षं नित्यं सर्वभूतानां तन्निह प्रेमस्रः अत्तस्य कुसुमश्यामः पद्मपुष्पं कदम्बमाल्यपुष्पं गायत्रे लक्ष्मीगतिः। ॐ वटुमन्त्रेश्वरः ब्रह्मा ऋषिः गायत्री छन्दः वटुरूपी ब्रह्मा विष्णु महेश देवता नागसूत्रस्य श्रीमान सुरेश चन्द्रदासः गृहर मंगलार्थे सर्वारिष्ट खण्डार्थे श्री महाभागवत पूजा संकल्पिते वटु ग्रहणे विनियोग। ॐ ह्रीं क्लीं श्लीं बटुकाय नमस्कार कर। ॐ श्रीकृष्णाय गोविन्दाय गोपीजन वल्लभाय नमो भागवत देवतांक प्रीत्यर्थे आसन नमः। ॐ नमो भागवत देवतांक प्रीत्यर्थे पादासन। गन्धद्वारं धराधर्षं नित्यपुष्टं करिष्ये ईश्वरं सर्वभूतानां त्वमिह प्रयवस्त्रः। ॐ नमो भागवत देवतांक प्रीत्यर्थे गन्धो नमः। आयुर्देहि रसो देहि प्रियं देहि त्वमेव च पुत्र पुत्र पौत्रेशं देहि मे भागवत देवतांक प्रीत्यर्थे ଭାଇ समर्पयामि। ଭାଇ ଭିଡ଼ିଓ କରିବନି? ତୁ କରୁନୁ। ପଦ୍ମାକ୍ଷಂ ତୁ କରିସାରେ। ସର୍ବସନಂ ତଳକୁ ध्यायते सर्वाधिकारं प्रीत्यर्थे दुवावदायकं पुष्पाञ्जलि समर्पयामि। ॐ अपवित्रो पवित्र वा सर्वावस्तु वस्तुभि वा या स्मरन्ति पुण्डरीकाक्षो सर्वभ्यन्तर शुचेः पापः पापकर्माणि पापात्मा पापसम्भवा त्राहिणं पुण्डरीकाक्षो सर्वपापहरति। भागवताङ्ग प्रीत्यर्थे पञ्चामृते समर्पयामि गङ्गाजले शुद्धस्नानं कुरु। अग्निकुण्डाय गङ्गाजले शुद्धस्नानं कुरु। ॐ अपवित्रो पवित्र वा सर्वावस्तु वस्तुभि वा या स्मरन्ति पुण्डरीकाक्षं सर्वभ्यन्तर शुचेः पापः पापकर्माणि पापात्मा पापसम्भवा त्राहिणं पुण्डरीकाक्षं सर्वपापहरति। এই দুইটা রক্ত। অত্তসে কুসুমশ্যাম পদ্মাসংকৃতবসनं কদম্বমানপুষ্প ধ্যায়তে হস্তগতি। অপবিত্র পবিত্র বা সর্ববস্তু বস্তু বা। ॐ गङ्गाजासरेषु सदा समुद्रच्चु सरासितो अयं तु जगमानसं दुरितं। ଆଉ ମା, ଭୋଗ ଆହୁରି ସଜାଡ଼ି ଦଉନି ନା? ଏତିକି ଭୋଗ, ସେ ଭୋଗ ସଜାଡ଼ି ଦଉନି। ଏଠି ତିନିଟା ଭୋଗ, କଳସ ଭୋଗ, ଏଠି ଭାଗବତ। ହଁ, ଆଉ ହଉଛି ବା ଏଇଠି। କାଟିଦେ। କଟା ସରିଲେ ଖାଲି ନଡ଼ିଆଟା ଆଉ। ଦେ, ନହେଲେ ଏଇଠି ବଦଳେଇ ପାଇଁ କମେଇ ଦବା ଆଉ। ନାଇଁ, ଅଛି ତ। ॐ गङ्गेश्च जमुनेश्च गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। कुरुक्षेत्रे गया गङ्गा प्रभासे पुष्करिणी च एतानि पुण्यतीर्थानि। संकल्पकाले श्री ମହାଭାଗବତ ଦେବତାଙ୍କ ପୂଜା ସଂକଳ୍ପିतं କୃପୟା। ଟିକେ ରହ, ଟିକେ ତଳେ ସିନ୍ଧୁ ଗୋଡ଼େଇ। ॐ विष्णु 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 शुक्लाम्बर धर विष्णु शशिवर्ण चतुर्भुजं प्रसन्नं वदन ध्याये सर्वविघ्न पश्यन्ति स्मते सकल कल्याण भजन जातं पुरुषोत्तम जनितं वदामि हरे। शङ्ख चक्र गदा पाणि दरेका नीलाच्युत गोविन्द पुण्डरीकाक्षो रक्षणं शरणगतः। ॐ विष्णु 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 अद्यः पुण्यानि विशिष्टे भूप्रदेशे।